ಮೂರನೇದು ಅಸ್ಮದ್ಗುರು ಪರಂಪರಾಯೈ ನಮೋ ನಮಃ. மூணாவதுல மத்தியத்தின ஆரம்பிக்குது. अस्मद्गुरु परंपरायै नमो नमः. मध्यमे भगवत्तत्त्वयाथाज्ञावाप्ति सिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः इति गीतार्थसंग्रहोक्ततृतीयः श्लोकः. यश्च मध्यमषट्कस्य अर्थसंग्रहम् उपपादितमर्थसंग्रहम् अस्मत्कृते समुपपादयति. तस्य गीतार्थसंग्रहरक्षायां पूर्वार्धः श्लोकः आलोकितः आसीत्. उत्तरार्धश्लोकस्य आरम्भः कार्यः. तत्र ज्ञानकर्माभिनिर्वर्त्यः भक्तियोगः प्रकीर्तितः इति वदन्ति. भक्तियोगस्य विशेषणं द्वितीयषट्के उपपाद्यमानः अर्थः भक्तियोगः. प्रथमषट्के उपपादितः अर्थः यो वर्तते तयोः उपपादितस्य अर्थस्य अत्रोक्त अर्थेन सह संगतिः ज्ञानकर्माभिनिर्वर्त्यः इत्यनेन सूचितः. प्रथम मध्यम षट्कयोः संगतिः ज्ञानकर्माभिनिर्वर्त्यः इत्यनेन सूचितः इति दर्शयति. अयं भक्तियोगः सामान्यः नास्ति. योऽयं भक्तियोगः ज्ञानयोगेन कर्मयोगेन च निर्वर्त्यः. नाम उत्पाद्यः. ज्ञानयोग कर्मयोगयोः द्वारा एव भक्तियोगः निष्पन्नः भवति. तन्निष्पन्नः भक्तियोगः इति वक्तव्यं. तदेव निर्वर्त्यः इत्युच्यते. निःशेषेण ज्ञानकयोग-कर्मयोगाभ्यामेव एषः भक्तियोगः संसाधितः भवति, निष्पाद्यः भवति, उत्पाद्यः भवति. आत्मतत्त्वविषयकज्ञानं नास्ति, कर्मविषयकज्ञानं नास्ति, तदानीं भक्तिः न निष्पद्यते. किं ज्ञानं? कर्मणि विशेषरूपेण भूयमानम् इदं ज्ञानं कीदृशम् इति चेत् स्वात्मतत्त्वज्ञानपूर्वक नित्यनैमित्तिकादिकञ्च निखिलं यत् कर्म वर्तते तत्सर्वमपि फलसंगकर्तृत्वत्यागपूर्वकं भगवदाराधनरूपम् इत्याकारकज्ञानेन सह विद्यमानः अयं कर्मयोगः नित्यनैमित्तिकप्रायश्चित्तादि निखिलञ्च आश्रमोक्तं वर्णोक्तञ्च कर्म, वर्णाश्रमानुगुणञ्च कर्म, पारंपरिकञ्च कर्म,
दायित्वानुगुणञ्च आगतं कर्म निखिलमपि कर्म फलसङ्गकर्तृत्वत्यागपूर्वकं भवेत् भगवदाराधनरूपं भवेत् तेनैव प्रशस्तः भक्तियोगः निष्पन्नः भवति। बहवः चिन्तयन्ति कर्मयोगे ज्ञानयोगस्य का आवश्यकता इति। कृते कर्मयोगे ज्ञानं निष्पन्नं भवति इति च चिन्तयन्ति। नित्यनैमित्तिकप्रायश्चित्तादिकं यदा अनुष्ठीयते तदानीं मृत्युतरणं भवति, पापविनाशो भवति, तेन विद्यया ज्ञानेन अमृतं प्राप्नोति इति ज्ञानयोगेनैव अमृतत्वप्राप्तिः। अतः ज्ञानयोगस्य कृते एव कर्मयोगः अङ्गभूतो भवति। कर्मयोगे ज्ञानयोगस्य कदापि अङ्गत्वम् इत्याकारकं तु सम्भवत्येव न। स एषः विचारः सर्वथा तुच्छः इत्यपि भावयन्तः वारं वारं रटन्तो भवन्ति बहवः। परन्तु भगवत्पादरामानुजार्यस्य हृदयं स्पष्टरूपेण यावता नावगम्यते तावता आस्माकीनमपि चिन्तनमेतादृशमेव स्यात्। आचार्याः किं भणन्ति? ज्ञानयोगः यो वर्तते, पूर्वकाण्डः यो वर्तते, नित्यनैमित्तिकप्रायश्चित्तादिकं च यत् विहितम् आश्रमोक्तं वर्णोक्तं च कर्म, वर्णाश्रमानुगुणं च निखिलं कर्म भगवदाराधनरूपम्। तत्कर्म निखिलमपि केवलं स्वर्गादि विभिन्न फलप्रापकरूपम् इत्येव अस्माभिः न चिन्तनीयम्। ईश्वरः एव पूर्वकाण्डे उत्तरकाण्डे उभयत्रापि प्रतिपाद्यः। अतः पूर्वोत्तरमीमांसयोः द्वयोः अपि शास्त्रैक्यं सुस्पष्टं यत् उपपादितं तत्पृष्ठभूमौ अस्माभिः विवेचनीयम्। इदम् आराधनरूपं भवति। तदैव तत् आराधनरूपं भगवन्मुखोल्लासार्थं भवति यदा च तत्र फलान्तर विवक्षा न भवति, फलान्तर अपेक्षा न भवति। अग्निहोत्रादिकं च दर्शपूर्णमासादिकं च नित्यनैमित्तिकप्रायश्चित्तादिकं च निखिलं च यत् काम्यादिकं च वर्तते तत्सर्वमपि केवलं विनियोगपृथक्त्वन्यायेन भगवदवाप्त्यर्थमेव, मोक्षार्थमेव, भगवदाराधनरूपमेव, भगवन्मुखोल्लासार्थमेव। यथा ध्यानेन भगवदाराधनरूपेण ध्यानेन चिन्तनेन अनुसन्धानेन तैलधारावदविच्छिन्न स्मृतिसन्ततिरूप भगवदनुसन्धानेन भगवान् सर्वात्मकः श्रीमन्नारायणः उल्लसितः भवति, सुप्रीतः भवति, तथा कैङ्कर्येणापि सुप्रसन्नो भवति। अतः इदं निखिलमपि सेवारूपं, कैङ्कर्यरूपं, आराधनरूपं, फलापेक्षारहितं, कर्तृत्व अभिमानमपि न स्यात्। अतः फलसङ्गकर्तृत्व त्यागपूर्वक ज्ञान अनुसन्धानमस्ति खलु। तद्विशिष्टं यत् कर्म वर्तते तत्र ज्ञानं तु विशेषणमेव भवति। अतः
ज्ञानयोग संवलित कर्मयोग। तदानीम् आत्मतत्त्वज्ञानं यद्वर्तते, स्वात्मतत्त्वज्ञानं यद्वर्तते, स्वात्मानञ्च स्वां भगवच्छेषरूपं भावयति चेदेव, दासानुदासरूपेण भावयति चेदेव आराधनरूपतां भजते। अतः आत्मतत्त्वज्ञानपूर्वक फलसंग कर्तृत्व त्यागपूर्वक कर्म, वर्णाश्रमोचितं कर्म, तेन कर्मणा भक्तियोगः निष्पन्नो भवति। अतः पूर्वं यः षट्कः वर्तते, प्रथमषट्कः, तदानन्तरिकः यः द्वितीयोऽयं षट्कः, यत्र च भक्तियोगः प्रतिपाद्यते, तेन सह प्रथमषट्कार्थस्य संगतिः योज्यते। अतः संगतिविशेषः, क्रमनियामकः संगतिविशेषः अत्र सूचितः। संसूच्यमानो भवति संगतिः इति दर्शयति। तदनुसारेण एव सप्तमारम्भे भाष्यम्। एवं संगतिविशेषक्रमः यथा अस्मत्कृते अवगतो भवेत्। ज्ञानयोग कर्मयोग ज्ञानयोगाभ्यां निष्पन्नोऽयं भक्तियोगः इत्याकारकः अर्थविशेषः अस्मत्कृते उपलब्धो भवेत् खलु। अतः तदनुगुणमेव भाष्यम्। ओ नहीं, फ्लास्क लेके नीचे फ्लास्क बोल दो, फ्लास्क ये नीचे ले जाओ। और गर्म पानी धो के, अच्छा गर्म पानी ज्यादा चाहिए पीने लायक, पूरा उकाड़े दो पानी। तदपि फिल्टर जलमेव भवेत्, एतत् न स्वीकर्तव्यं। बाटल् भवति चेत् चिन्ता नास्ति। ज्ञानकर्म तदनुसारेण सप्तमारम्भे भाष्यं। प्रथमेन अध्यायषट्केन परमप्राप्य भूतस्य परस्य ब्रह्मणो निरवध्यस्य प्राप्परस्य निरवध्यस्य निखिल जगदेककारणस्य सर्वज्ञस्य सर्वभूतात्मभूतस्य सत्यसंकल्पस्य महाविभूतेः श्रीमतो नारायणस्य प्राप्त्युपायभूतं तदुपासनं वक्तुं तदङ्गभूतात्मज्ञानपूर्वककर्मानुष्ठानसाध्यं प्राप्तुः प्रत्यगात्मनो याथात्म्यदर्शनमुक्तम्। इदानीं मध्यमेन षट्केन परब्रह्मभूत परमपुरुषस्वरूपं तदुपासनं च भक्तिशब्दवाच्यमुच्यते इति एतावत्पर्यन्तं भाष्यवाक्यम्। प्रथमेन अध्यायषट्केन किमुक्तं? प्रत्यगात्मनो याथात्म्यदर्शनम् उक्तं। तत्प्रत्यगात्मनः याथात्म्यदर्शनं कीदृशं? यथार्थरूपेण प्रत्यगात्मानम् अवगच्छेत्। अयमात्मा जीवः सर्वथा परमपुरुषस्य शेषभूतः, परमपुरुषस्य दासभूतः, परमपुरुषस्य अंशभूतः, परमपुरुषस्य शरीररूपभूतः इति यथार्थरूपेण स्वात्मानम् अवगच्छेत्। यथार्थरूपेण स्वात्मा अवगतिः कर्मयोगसाध्यं, कर्मानुष्ठानसाध्यं। स्पष्टयन्ति।
तदंग आत्मज्ञानपूर्वक कर्मानुष्ठान साध्यम प्रत्यगात्मनो याथात्म्य दर्शनम नित्य नैमित्तिक प्रायश्चित्तादिकं कुर्वन्नेव सः स्वात्मानम् अवगन्तुं शक्नोति। परमपुरुष आराधनरूपेण यदा नित्यनैमित्तिक प्रायश्चित्तादिकम् अनुतिष्ठति तदानीमेव अहं कः इत्याकारकं यथार्थज्ञानम् अवाप्तं भवति। एतादृश यथार्थज्ञानं आत्मज्ञानपूर्वक कर्मानुष्ठान साध्यम परमात्मानं विज्ञाय यदि स्वात्मज्ञानं भवति तत् केन भवति? परमात्मतत्त्वज्ञानेन भवति। किमिति? अयम् ईश्वरः परं श्रेष्ठः शेषी ईश्वरः परं ब्रह्म इति ज्ञानं भवति चेदेव स्वस्मिन् शेषत्वज्ञानं भवति। यावता स्वस्य पुरस्ताद् विद्यमानं परमपुरुषं परव्यूह विभवान्तर्याम्यर्चावताररूपेण विद्यमानं परमपुरुषं परस्वरूपेण नावगच्छति तावता स्वस्मिन् अपरत्वज्ञानम् अवरत्वज्ञानं न भवति। परं ब्रह्म इति ज्ञानं भवेत्। सः सर्वकारणकारणः महाविभूतिः हेयप्रत्यनीकः समस्तकल्याणगुणाकरः इत्याकारक निखिल विशेषण विशिष्टत्वेन रूपेण परमपुरुषम् अवगच्छामः चेत् तदानीं तस्मिन् परत्वज्ञानं भवति, शेषित्वज्ञानं भवति। यदा च तस्मिन् शेषित्वज्ञानं भवति तदानीं किमपेक्षया अयं शेषी? आत्मापेक्षया, प्रत्यगात्मापेक्षया, स्वात्मापेक्षया। तदानीं स्वात्मानमपि अवगच्छति। एतादृशज्ञानपूर्वकमेव कर्मानुष्ठानं भगवदाराधनरूपं भवति। अन्यथा भगवदाराधनरूपत्वं तस्मिन् कर्मणि न भवत्येव। परमपुरुषे परत्वज्ञानं नास्ति चेत् एतादृशं ज्ञानं भवितुं नार्हति। अतः स्पष्टयन्ति। पश्यन्तु अत्र यं नारायणस्य प्राप्त्युपायभूतं नारायणः एतादृशः तस्य प्राप्त्यर्थम् उपासनमेव साधनम्। उपासनञ्च ध्यानादिरूपं तदुपासनं वक्तुं तदङ्गभूत कर्मानुष्ठानम् अपेक्षितम्। तदुपासनम् अग्रे उपपादयिष्यति स एव भक्तियोगः। तदर्थं कर्मज्ञानम् अपेक्षितम्। तत् स्वात्मविषयक याथात्म्यज्ञानपूर्वकं भवेत् इत्युपपादयति। भाई बोले हैं 7 बजे निकलना है, तो उससे पहले अभी निकलेंगे तो अच्छा रहेगा, ट्रैफिक थोड़ा कम होगा। 7 बजे निकलेंगे तो किसको जाना है? आप कुछ बोल रहे थे ना 7 बजे निकलना। ना ऐसा कुछ वो आ गए। हाँ वो आ गए। और प्रदीप भाई हैं तो निकलना है तो अभी निकल सकते हैं। हाँ चिंता नहीं, मैं आता हूँ थोड़ी देर में, आरती में आके बाद में जाता हूँ। ओके। आज ट्रैफिक ज़्यादा हो गई, नहीं तो देर में जाएंगे, नहीं तो नहीं जाएंगे।
यत् इदानीं मध्यमषट्केन परब्रह्मभूतपरमपुरुषस्वरूपम् परमपुरुषस्वरूपं तदुपासनञ्च भक्तिशब्दवाच्यमुच्यते। परमपुरुषस्वरूपोपपादनमपि भवति, उपासनमपि अत्र प्रतिपाद्यते। उपासनमेव भक्तियोगः। भक्तियोगः उपासनं किं विषयकम् इति चेत् भगवद्विषयकम्, ईश्वरविषयकम्। कोऽयमीश्वरः इति चेत् सः यः पूर्वोक्तः तत्तादृशः इति वारं वारं परमपुरुषस्वरूपप्रतिपादनपुरस्सरमेव तत्साधनभूत उपासनस्यापि उपपादनं भवति। तदुपासनमेव भक्तियोगः। सः भक्तियोगः एतस्य द्वितीयषट्कस्य विषयः। अतः द्वितीये षट्के ज्ञानकर्माभिनिर्वर्त्यः भक्तियोगः प्रकीर्तितः तत्रन्वयः। अतः परब्रह्मभूतपरमपुरुषस्वरूपं तदुपासनञ्च भक्तिशब्दवाच्यम्। भक्तिः यत् परमपुरुषस्वरूपमेव भक्तिः। ध्यानं स्वरूपमपि अत्र उपपाद्यते अस्मिन् षट्के। उपासनञ्च भक्तिशब्दवाच्यत्वेन रूपेण अत्र उपपाद्यते। तदेतदुत्तरत्र एतदेव अत्र उपपाद्यमानम् उपासनविषयकमेव भक्तियोगमेव इति उपपादयितुमग्रेपि यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। सर्वेषां प्रवृत्तिः एव मुख्यरूपेण भवति। न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत्। कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः। प्राकृतिकं स्वरूपं तत् कर्म कर्तव्यमिति। एकमपि क्षणं तूष्णीं तु न तिष्ठत्येव। अतः भूतानां प्रवृत्तिः स्वाभाविकी। यतः भूतानां प्रवृत्तिः, यतः यस्मात् कारणात् परमपुरुषः एव एतेषां सर्वेषां प्रवृत्त्यादिकं कारयति। तेनैव परमपुरुषेण सर्वत्र भूतेषु व्याप्य विद्यमानरूपेण व्याप्य विद्यमानतत्त्वरूपेण भवति सः परमपुरुषः एव। प्रवृत्तिः कारयितव्या, अतः सर्वत्रापि व्याप्तिरपेक्षिता। यदि मयि ततरूपेण व्याप्यरूपेण न भवत्येव तर्हि मत्तः प्रवृत्तिं कः कारयति? स एव खलु कारयति। अतः तस्य व्याप्तिः अनिवार्या। यतः यस्मात् कारणात् प्रवृत्तिः, येन च परमपुरुषेण इदं निखिलमपि जगत् भूतजातं ततं
व्याप्तम तद्विषयकम अर्चनम केन करोति स्वकीय कर्मणा करोति स्वकर्मणा तस्य अर्चनमेव करोति तम अभ्यर्च्य आराधनं करोति अतः कर्म एतस्य प्रारब्धरूपेण विद्यमानं यत् कर्म वर्तते नित्यनैमित्तिक प्रायश्चित्तादिरूपेण विद्यमानं निखिलमपि कर्म स्वकीय प्रारब्ध कर्मणां च सर्वेषां पापानां च विनाशः कर्मणाम् अर्चनरूपेण भवति। इदं कर्म अर्चनारूपम् अभ्यर्चनारूपं यदा भवति तदानीमेव एतस्य जीवस्य कृते सिद्धिः भूतस्य कृते एव भूतजातस्य कृते एव सिद्धिः। तरुगुल्मादिकम् अपि स्वकीयं यत् कर्म वर्तते तत् कर्तव्यं तत् करोत्येव। जलादिकमपि पर्वतमहीधरादिकमपि भूतजातमेव पृथिव्यप्तेजो वायुवादिकमपि जीवोऽपि स्वकर्मणा अभ्यर्चनं करोति। स्तंभः इति सः दिव्यदेवालये स्तंभरूपेण भवति सः सततं सहस्राधिकवर्षपर्यन्तमपि भूत्वा तन्मन्दिरस्य स्तंभः सततरूपेण तस्य वहनं कृत्वा स्वकीयं कर्म निर्वर्तयति। एवं निखिलमपि भूतजातं चेतनः अपि अचेतनमपि स्वकर्मणा अभितः अर्चनं करोति। एवं एषः जीवः अपि स्वस्य कृते यत् कर्म वर्तते नित्यनैमित्तिक प्रायश्चित्तादिकं तत्सर्वमपि अर्चनारूपेण आराधनरूपेण अनुष्ठाय तमभ्यर्च्य तं कारणमभ्यर्च्य येन इदं ततं तम् अभ्यर्च्य यतः सर्वेषां च समेषां प्रवृत्तिः तमभ्यर्च्य सिद्धिं विन्दति। मानवरूपेण भूत्वा सिद्धिं प्राप्नोति। यतोहि मानवजन्मनि एव तत्कृते विवेकादिकं भवति, चिन्तयति, बुद्ध्यादिकं वर्तते, अनुतिष्ठति, अतः सिद्धिं प्राप्नोति। विमुच्य निर्ममः शान्तो एतादृशकर्मादिकम् अनुष्ठाय विशेषेण मुक्तः भवति, ममत्वरहितः भवति, उपशान्तः भवति। स्वकीय प्रारब्धादि यद्यद्वर्तते तैः सर्वैः अपि विशेषेण मुक्तो भवति। अविद्यया मृत्युं तीर्त्वा कर्मणा मृत्युतरणं कृत्वा अविद्या कर्म संज्ञान्या तृतीया शक्तिरुच्यते। अविद्या कर्म अविद्यया कर्मणा मृत्युतरणं विमुच्य ब्रह्मभूयाय कल्पते।
भूयः ब्रह्म भवति इति चेत् कोऽर्थः सततं भगवदनुसन्धानमेव कुर्वन् तस्मिन्नेव लीनो भवति। भूयः इति चेत् अधिकः ब्रह्माधिकः अधिकादधिकं परमपुरुषस्य अनुसन्धाने एव भवति। अतएव खलु भक्ताः भागवताः भगवती एव रताः भवन्ति ते ब्रह्मभूयाः। ब्रह्मभूयाय अधिकादधिकरूपेण ब्रह्मत्वप्राप्त्यर्थं नाम परमपुरुष अनुसन्धान साहित्यं प्राप्त्यर्थं साहित्यप्राप्त्यर्थं तस्मिन्नेव अधिकादधिकरूपेण लीनाः भवन्ति ब्रह्मभूयाः भवन्ति ब्रह्माधिकाः भवन्ति अनुसन्धानमेव कुर्वाणाः भवन्ति। तदर्थं कल्पते। सत्यं खलु लोकेऽपि वयं पश्यामः यः प्रथमवारं मन्दिरं वारं वारं गच्छति अनन्तरम् अधिकादधिकं गच्छति अनन्तरं कैङ्कर्यादिषु लीनो भवति परमपुरुषस्य अनुसन्धानमेव कुर्वन् भवति जपदिपादिकं करोति शास्त्राध्ययनं करोति कर्मानुष्ठानादिकं करोति भगवतः नित्य अनुसन्धानं कुर्वन् अधिकादधिकरूपेण तस्मिन्नेव स्वकीयं पूर्णं समयं यापयति ब्रह्मभूयाय कल्पते। ब्रह्मभूतः भवच्चेत् ब्रह्मभूयः भवच्चेत् अधिकादधिकरूपेण परमपुरुषस्य अनुसन्धाने एव लीनः भवति चेत् न शोचति न काङ्क्षति तत्कृते दुःखमपि न भवति। जगतीतले विद्यमाने यस्मिन् कस्मिन्नपि विषये काङ्क्षा आकाङ्क्षा इच्छा अभिलाषा सर्वथा न भवति। काङ्क्षा अस्ति चेदेव खलु तस्य अनुपलब्धौ शोकः। काङ्क्षा एव नास्ति आकाङ्क्षा एव नास्ति इच्छा एव नास्ति अभिलाषा एव नास्ति अतः नैव शोकः न शोचति न काङ्क्षति निर्द्वन्द्वः सुखं दुःखं शीतं औष्ण्यं किमपि नास्ति तत्कृते नित्यसत्त्वस्थः नित्यं पूर्णरूपेण सार्वकालिकरूपेण सत्त्वगुणोपेतः। रजस्तमसोः सम्बन्धो भवति चेदेव काङ्क्षादिकम् अलाभे शोकादिकं सर्वं भवति। नित्यसत्त्वस्थः सत्त्वस्वरूपे परमपुरुषे एव स्थितः सत्त्वस्थः सत्त्वे तिष्ठति इति सत्त्वस्थः। तत्कृते पूर्णरूपेण समभावः आगच्छति। भूतसामान्ये एव समत्वम्। समस्सर्वेषु भूतेषु मद्भक्तिं परां भक्तिं लभते। मद्भक्तिं मज्ञानं मद्विषयक सतत अनुसंधानं मद्विषयकं ध्यानं निरन्तररूपेण अनुसंधानम् उपासनं यद्वर्तते तत् भक्तिशब्देन उच्यमानम्। आदरातिशय ज्ञानपूर्वकरूपेण आर्तरूपेण परमपुरुषविषयकज्ञानम् अनुसन्धानं सततरूपेण तत्कृते भवति। परां भक्तिं लभते इति च उत्तरत्र वक्ष्यते 18 अध्याये। अतः
कर्म इत्याकारकम आराधन रूपम कर्म, भगवदाराधन रूपम फल प्रापक रूपम कर्म कार्याय न कल्पते, पुनः बंधाय कल्पते। स्वर्गादिकम उद्दिश्य यदि कर्मादिकम अनुतिष्ठति तर्हि पुनरपि तत्फलादिकम अवाप्य क्षीणे पुण्ये मर्त्यलोकं विशन्ति इत्याद्युक्तरीत्या इदं प्रकृतिलोकमेव अश्नुते। अतः तत्कर्म आराधनरूपं भवेत्। तादृशज्ञानयोगेन विशिष्टं कर्म तत्। अतः कर्म आराधनरूपं कर्म तस्मिन् ज्ञानस्य वैशिष्ट्यं सुज्ञाः एव अवगन्तुम् अर्हन्ति। भगवद्भावुकाः एव अवगन्तुम् अर्हन्ति। अहं ब्रह्मास्मि इत्यादि भावनया स्वामेव ईश्वरं मन्वानैः एवं रूपेण अवगत्य अनुसन्धानं शक्यमेव न। केवलम् इंटेलिजेंसी इत्येवं रूपेण उच्यते खलु। तत्तादृश बुद्धिमत्ता प्रतिभा तज्ज्ञानेन तादृशेन मोक्षः परमपुरुषः प्राप्यः न भवति, भक्त्या प्राप्यः भवति। ज्ञानेन परमपुरुषस्य अवाप्तिः सर्वथा शक्या न इत्येतद् विचिन्त्यैव भक्त्या उपासनेन अनुसन्धानेन सतत अनुसन्धानेन परमपुरुषः प्राप्यः। तादृशं सतत अनुसन्धानम् एकविषयकं भगवद्विषयकम् ईश्वरविषयकं भवितव्यं चेत् स्वस्मिन् अवरत्वज्ञानं भवेत्, प्रेमपूर्वकरूपेण परमपुरुषस्य अनुसन्धानं भवेत्। तत्तु भगवदाराधनरूपज्ञानेनैव भवति। भगवदाराधनरूपकर्मादिना एव शक्यम्। आराधनरूपं कर्म तदानीमेव भवति कर्म अनुष्ठानवेलायामेव एषः भगवन्तं तं परमपुरुषम् आराध्यं परत्वेन रूपेण यदि अवगच्छति तदा क्रियमाणं कर्म च फलान्तरप्रापकम् इत्येवं रूपेण परिज्ञानं न भवेत्। क्रियमाणं कर्म भगवत्प्रापकम् इत्येवं रूपेण भवेत्। तदानीमेव स्वकीयमृत्युतरणं भवति, पापविनाशः भवति। अतः एतत् सर्वं मनसि निधाय उच्यमानम् अर्थतत्त्वं स्वामी वेंकटनाथाः वेदान्तदेशिकाः अक्षरशः विविच्य अस्मत्कृते दर्शयन्ति। तैरेव भणितं वाक्यम् अग्रे परमपुरुषेण एव उच्यमानं गीतावाक्यं सर्वमपि उपादाय अत्र अस्मत्कृते समुपदर्शयन्ति। अतः अयं भक्तियोगः कः चेत् भक्तिरेव योगः, भक्तियोगः। परमपुरुषविषयकनिरन्तर अनुसन्धानमेव, निरन्तर अनुसन्धानमिति चेत् योग एव खलु। सः परमपुरुषे योग एव।
परमपुरुषयोगेनैव परमपुरुषमवाप्तुं शक्नोति। परमपुरुषस्य निरन्तर अनुसन्धानरूपयोगेनैव उपासनेनैव अनुसन्धानेनैव सः प्राप्यः, भगवान् प्राप्यः, ईश्वरः प्राप्यः, मोक्षः प्राप्यः, लोकान्तरप्राप्तिरूपः मोक्षः प्राप्यः। तदपि अस्माभिः दृढरूपेण विश्वासपूर्वकम् अवगत्य अनुसन्धेयम्। योगः सन्नहनोपाध्याय उपाय ध्यान संगति युक्तिषु। योगः सन्नहनोपाय ध्यान संगति युक्तिषु। योग शब्दः उपाय रूपेणापि भवति, ध्यान रूपेणापि भवति। अतः भक्तिरेव योगः, भक्तिरेव योगः चेत् भक्तिरेव ध्यानं, योगः ध्यानं। योगः ध्यानं, योगः उपायः, योगः संगतिः, तदर्थे अपि अस्ति। योगः सन्नहनं, सम्यक् योजनं, तदर्थे अपि अस्ति। अत्र योगशब्दः भक्ति ध्यानम् इत्यर्थे भवति। अतः भक्तिरेव योगः चेत् भक्तिरेव ध्यानं। तेन ध्यानेनैव प्राप्यं परं ब्रह्म। भक्त्या एव प्राप्यं परं ब्रह्म। भक्तिरूपापन्नं ध्यानं, भक्तिरूपापन्नं तैलधारावदविच्छिन्न स्मृतिसन्ततिरूपं ज्ञानम्। अतः ज्ञानयोगेन परमपुरुषः प्राप्यः, ज्ञानेन प्राप्यः इत्येतस्मिन् विषये अस्मत्कृते विप्रतिपत्तिर्नास्ति। परन्तु तत् ज्ञानं कीदृशं? भक्तिरूपापन्नं ज्ञानं, प्रेमाविष्टं परमपुरुषस्य निरन्तर अनुसन्धानरूपं ज्ञानम्, आराधनरूपं तत् ज्ञानम्। एतस्य परमपुरुषस्य निरन्तर अनुसन्धानमपि एकम् आराधनम्। अतः ज्ञानाराध्यः इत्युच्यते ज्ञानकाण्डे। ज्ञानेनापि ध्यानेनापि परमपुरुषस्य आराधनमेव। तदेव मानसी पूजा इत्युच्यते, मानसयागः इत्युच्यते। मनसापि परमपुरुषस्य अनुसन्धानेन यागादिकम् आराधनमेव। एतादृश आराधनचिन्तनेनैव आराध्यस्य प्राप्तिः, आराधनार्थमेव मोक्षलोके नित्यकैङ्कर्यार्थमेव भवति। अतः नित्यसेवारूपमोक्षप्राप्त्यर्थम् अयं भक्तियोगः उपायरूपेण कल्पते इत्येव वैष्णवानां प्रक्रिया। इति पाठात् योगशब्दः, अयं योगः उपायरूपो भवति। ध्यानरूपेण विद्यमानः अयं योगः उपायः। अतः योगशब्दः अत्र उपायपरः। भक्तियोगः, भक्तिः योगरूपो भवति, उपायरूपो भवति। ध्यानम् उपायरूपं भवति। तादृश उपायरूपः भक्तियोगः अत्र मध्यमे षट्के प्रकीर्तितः। ध्यानपरत्वेपि सामान्यविशेषरूपतया अन्वयसिद्धिः। तदेव उक्तं खलु। योगः ध्यानम् इति भवति चेदपि
भक्तियोगः चेत् सामान्यविशेषरूपेण सामान्यरूपेण योगः इत्यनेन ध्यानमुक्तं विशेषरूपेण भक्त्याख्यं ध्यानम् अतः एव भक्तिरूपापन्नं ज्ञानमित्युच्यते। कोऽयं योगः ध्यानं कीदृशं भक्तिरूपं ज्ञानं भक्त्यात्मकं ज्ञानम् इत्यर्थः ध्यानम् इत्यर्थः। प्रेमपूर्वकमनुसन्धानं भक्तिः तादृशं ध्यानमपेक्षितम्। सततं केवलं परमपुरुषस्य किमपि बिन्दुरूपेण चैतन्यरूपेण अन्वयरूपेण साक्षात् इत्येवं रूपेण प्रकाशरूपेण एवम् अनुसन्धानेन तत्र प्रेमपूर्वकमनुध्यानं न भवति। अत एव उक्तं प्रेमपूर्वकमनुध्यानं भक्तिरित्यभिधीयते इति। प्रेमपूर्वमनुध्यानं भक्तिः तदेव योगशब्देन अग्रे उच्यते ध्यानमिति। अतः भक्तिरूपापन्नं ज्ञानम् इत्युक्तम्। ध्यानम् इति सामान्यरूपेण उक्तं कीदृशं ध्यानमिति चेत् भक्तिरूपापन्नं ज्ञानम् इति विशेषरूपेण उच्यते। अतः भक्तियोगः। अतः योगशब्दस्य उपायरूपेणापि अर्थः ग्राह्यः ध्यानरूपेणापि अर्थः ग्राह्यः। यतोहि उक्तः योगशब्दः ध्यानपर्यायोऽपि भवति योगशब्दः उपायपर्यायोऽपि भवति। अत्र योगशब्दः ध्यानरूपेण उच्यते अत्र योगशब्दः उपायरूपेणापि उच्यमानः भवति इत्यभिप्रायः। प्रकीर्तितः प्रकृष्टतया कीर्तितः प्रकीर्तितः विषयतः कार्यतश्च प्रकृष्टतया कीर्तितः। प्राकृष्ट्यं प्रकृष्टत्वं कीदृशं भक्तियोगः प्रकृष्टरूपेण कीर्तितः। भक्तियोगः कार्यतः अपि उक्तः विषयतः अपि उक्तः इति कर्तव्यतातः अपि उक्तः। भक्तिः अत्र विषयरूपेण प्रतिपादितः मध्यमे षट्के। भक्तिः अस्मिन् मध्यमे षट्के इति कर्तव्यते। कथं कर्तव्या एषा भक्तिः इत्थम् एवम् इति कर्तव्यतारूपेणापि भक्तिः कीर्तिता। नाम प्रेमपूर्वकमनुध्यानं कीदृशं भवितव्यं कथं भवति कथं कुर्मः चेत् तद्ध्यानम् उपायः प्रेमपूर्वकमनुध्यानं भवति आराधनरूपं भवति भगवत् प्रीणनयोग्यं भवति। सततं केवलं चिन्मात्ररूपेण विद्यमानस्य तस्य प्रकाशरूपेण अंगुष्ठमात्रत्वेन रूपेण विद्यमानस्य तस्य अनुसन्धानं कुर्मः चेत् बिन्दुरूपेण वा कुर्मः चेत् प्रेमपूर्वकमनुध्यानं न भवति। सकलविशेषणविशिष्टत्वेन रूपेण विद्यमानं तं परमपुरुषं परत्वेन रूपेण सकलकल्याणगुणाकरत्वेन रूपेण हेयप्रत्यरीकत्वेन रूपेण यथा स्तोत्रादिषु स्तुतिः क्रियते तथा परमपुरुषस्य अनेकविशेषणविशिष्टत्वेन रूपेण अनुसन्धानं भवति खलु। निरवधिकातिशयरूपेण विद्यमानगुणवैशिष्ट्यम् अनुसन्धेयम्। तदानीमेव तदनुसन्धानम् इत्याकारकं प्रेमपूर्वकमनुध्यानं भवति। अन्यथा प्रेमपूर्वकं कथं स्यात् केवलम् एकाग्रता काचन समागच्छति। एकाग्रता समागच्छति इत्यनेन नाम बुद्धिः एकाग्रा भवति चित्तम् एकाग्रं भवति
इंद्रियाणि एकाग्राणि भवन्ति आत्मा तदग्रः भवति परंतु प्रेमपूर्वक अनुध्यानं भक्तिरूपयोगः इत्याकारकः तदैव भवति तं परमपुरुषं समस्तगुणविशिष्टत्वेन रूपेण परात्पररूपेण अनुसन्धानं करोति चेत् अतः तत्तादृशमनुसन्धानम् इति कर्तव्यं नाम भक्तियोगः कीदृशः अत्र भगवत्प्रापकरूपः भवति उपायरूपः भवति प्रकृष्टध्यानरूपः भवति इत्यपि अत्र प्रतिपाद्यते अतः अयं भक्तियोगः इति कर्तव्यतातः विषयतः एवं कार्यतश्च कीर्तितः उपपादितः तदग्रे चतुर्थः श्लोकः एवं षट्कद्वयोक्त नानाविधतत्त्वहितविषोधनपरं क्रमात् अन्तिमषट्क त्रिकद्वयम् इत्यभिप्रायेण आह तदग्रिमेव ज्ञापयामः। श्रीमते रामानुजाय नमः।